विनायकाय नमः विनायकाय नमः धूमकेताय नमः धूमकेताय नमः विद्यारम गणाध्यक्षाय नमः गणाध्यक्षाय गणाध्यक्षाय नमः गणाध्यक्षाय नमः पालचंद्राय नमः पालचंद्राय नमः गोजाननाय गजाननाय नमः गजाननाय एलिफेंट गजाननाय नमः I don't understand. That's not the reason why I'm not pronouncing it properly. वक्रतुंडाय नमः वक्र वक्रतुंडाय नमः तुंडाय नमः सूर्पकर्णाय नमः सूर्पकर्णाय नमः हेरंबाय नमः हेरंबाय नमः स्कंद पूर्वजाय नमः पूर्वजाय नमः षोडश षोडश नाम नमः विद्यारंभे विद्यारंभे विवाहे च विवाहे च प्रवेशे प्रवेशे निर्गमे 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 संग्रामे संग्रामे सर्वकार्येषु सर्वकार्येषु ముట్టుకోవడానికి కాదు ఇప్పుడు పరవాణం పెడుతుంది కదా ఫస్ట్.